देशे अद्य सप्तत्रिंशत् स्थानेषु आयोज्यन्ते वृत्तिमेलकानि। प्रधानमंत्री दृश्यश्रव्यमाध्यमेन 150,000 नवनियुक्तेभ्यः समर्पयेत् नियुक्तिपत्रं। संबोधनम् अपि कुर्यात् प्रधानमंत्री। अद्य छिंदवाड़ा इत्यत्र नैर्वाचनिक संगरे समुपस्थास्यति गृहमंत्री अमितशाहः। तत्रैव दमोह इत्यत्र प्रचार यात्रां करिष्यति प्रियंका गांधी। मिजोरम राज्यस्य त्वीचावंग इत्यत्र जेपी नड्डाः, अथ च छत्तीसगढ़ राज्यस्य भानुप्रतापपुरे फरसगांव इत्यत्र च राहुल गांधी करिष्यति प्रचार यात्रायाः नेतृत्वम्। झारखंड राज्ये अद्य भवेत् भाजपा दलस्य संकल्प यात्रायाः समारोपः। रांची स्थिते हरमू मैदान इत्यत्र आयोक्ष्यमाणे मुख्य समारोहे सम्मिलितः भविष्यति भाजपा अध्यक्षः जेपी नड्डाः। गाजा इत्यत्र प्रवर्तमानासु वैमानिकाक्रमणस्थितिषु एव संयुक्तराष्ट्रमहासभायां मानवीयाधारे पारितं गतः संघर्षविरामप्रस्तावः। 20+ देशैः कृतं समर्थनं, बन्धकमोचनम् अथ च निर्बाधरूपेण गाजां यावत् मानवीय साहाय्य प्राप्तेः आह्वानं कृतम्। क्रिकेट विश्व प्रतियोगितायां अद्य स्पर्धाद्वयं क्रीडिष्यते। ऑस्ट्रेलिया न्यूजीलैंड दलयोः अथ च नीदरलैंड बांग्लादेश दलयोः भवेत् क्रीडाद्वन्द्वः। गतदिने खेलिते द्वन्द्वे दक्षिण अफ्रीका दलेन पाकिस्तान दलं 1-0 पराभूतमासीत्। अभिवादये, अहमस्मि गवीश द्विवेदी, अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेन्द्र मोदी अद्य दृश्य श्रव्य तंत्र माध्यमेन 150,000 नूतन कर्मिभ्यः नियुक्ति पत्राणि वितरिष्यति। अस्मिन् अवसरे प्रधानमंत्री तान् संबोधयेत्। वृत्ति मेलकस्य आयोजनं देशे 37 स्थानेषु आयोज्यमानमस्ति। एताः नियुक्तयः केन्द्र प्रशासनस्य विभागेषु सममेव राज्येषु केन्द्र शासित प्रदेशेषु अपि भवन्ति। नवनियुक्ताः रेल गृह शिक्षा प्रभृति मंत्रालयानां विभिन्नेषु विभागेषु भवन्ति। भाजपा दलस्य वरिष्ठः नेता अथ केन्द्रीय मंत्री च अमितशाहः अद्य मध्यप्रदेशे नैर्वाचनिक प्रचारे सम्मिलितः भवेत्। सः अद्य कांग्रेस प्रत्याशिनः पूर्व मुख्यमंत्रिणः च कमलनाथस्य क्षेत्रं गत्वा जुन्नारदेव इत्यत्र नैर्वाचनिकीं यात्रां करिष्यति। यद्यपि इतः पूर्वम् अपि अमितशाहः छिंदवाड़ा इत्यत्र गतवान्। वस्तुतः ऐषमः भाजपा दलं सर्वथा प्रयतमानमस्ति यत् कमलनाथः तदीय क्षेत्रे एव पराजितः भवेत्। एतदनन्तरं अमितशाहः जबलपुरे, भोपाले, नर्मदापुरम् इति संभागे च भाजपा कार्यकर्तृभिः सह उपवेशनं करिष्यति। कथ्यमानमस्ति अमितशाहः एतस्मिन् उपवेशने कार्यकर्तृणां प्रतिस्पन्दनानि स्वीकृत्य चर्चां करिष्यति। मध्यप्रदेशस्य महासंग्रामे अद्य कांग्रेस महासचिवा प्रियंका गांधी अपि निर्वाचन प्रचारं करिष्यति। अद्य सा दमोहं गमिष्यति। मध्याह्ने प्रायः 12 तया सह पूर्व मुख्यमंत्री कमलनाथः अपि आगमिष्यति। प्रियंका गांधी महासभां महाराणा प्रताप प्रांगणे करिष्यति। बुंदेलखंडस्य तस्याः एषा प्रथमा यात्रा भविष्यति। कांग्रेस नेता राहुल गांधी छत्तीसगढ़े अद्यारभ्य द्विदिवसीय यात्रायै गमिष्यति, यत्र सः अनेकाः जनसभाः करिष्यति। अद्य राहुल गांधी बस्तर संभागस्य कांकेर जनपदस्य भानुप्रतापपुरे, कोंडागांव, फरसगांव इत्येतयोः क्षेत्रयोः कांग्रेस प्रत्याशिभ्यः मताह्वानं करिष्यति। छत्तीसगढ़े नवंबर मासस्य 7 दिनांके प्रथमे चरणे 20 आसनेषु मतदानं भविष्यति। झारखंड राज्ये अद्य भाजपा दलस्य संकल्प यात्रा समापयिष्यते। प्रदेशाध्यक्षः बाबूलाल मरांडी इत्यस्य नेतृत्वे संकल्प यात्रा आरब्धा आसीत्। अस्याः समापन समारोहः रांची नगरस्य हरमू प्रांगणे भविष्यति। कार्यक्रमे दलस्य राष्ट्रीय अध्यक्षः जेपी नड्डाः आगमिष्यति। जेपी नड्डा मिशन 2024 अर्थात आगामी लोकसभा विधानसभा निर्वाचनानि आश्रित्य दलस्य कार्यकर्तॄन् सज्जता विषये संबोधयिष्यति। हरमू प्रांगणे आयोजिष्यमाणम् एतं कार्यक्रमं भव्यं निर्मातुं दलपक्षतः अत्युत्साहेन सज्जताः विधीयन्ते इति।
प्रधानमंत्री नरेन्द्र मोदी गतदिने चित्रकूट प्रवासावधौ श्री तुलसी पीठ परिसरस्थिते मंदिरे पूजां कृतवान्। तत्रैव संस्कृत महाविद्यालयस्य अवलोकनं कृत्वा जगद्गुरु रामभद्राचार्यं अपि तुलसी पीठ न्यासे मिलितवान्। प्रधानमंत्री एतस्मिन् कार्यक्रमे संस्कृत भाषां प्रशंसितवान्, अथ देशस्थितानां संस्कृत विरोधिनां आलोचनां कृतवान्। प्रधानमंत्री उक्तवान् एतस्याः संस्कृत भाषायाः उपेक्षा कर्तारः पुनः सत्तां नैव प्राप्नुयुः इति। दो मित्र हैं, सांसारिक दृष्टि में लोक में मेरे मित्र हैं नरेंद्र भाई मोदी, ये कोई चाटुकारिता नहीं। भारत के यशस्वी प्रधानमंत्री नरेंद्र भाई मोदी और अलौकिक मित्र हैं भगवान श्री कृष्ण। गाजा क्षेत्रे मानवीय आधारे संघर्ष विराम परः प्रस्तावः संयुक्त राष्ट्र महासभायां पारितं गतः। अस्य प्रस्तावस्य पक्षे 20+ अभवन्, तत्रैव विरोधे केवलं 14 मतानि आसन्। अत्र भारत ब्रिटेन कनाडा जर्मनी देशान् समेत्य 45 देशाः मतदाने भागं न गृहीतवन्तः। अस्मिन् प्रस्तावे इज़राइल हमासयोः मध्ये मानवीय आधारे अनुक्षणं संघर्ष विरामाह्वानं कृतमस्ति। सममेव निर्बाधरूपेण गाजां यावत् मानवीय साहाय्य प्राप्तेः आह्वानं कृतं, यस्मिन् जलविद्युदापूर्तिः सामग्री वितरणं च पुनरारम्भाय आह्वानमस्ति। अमेरिका, इज़राइल, ऑस्ट्रेलिया, क्रोएशिया, चेक गणराज्य, फिजी, ग्वाटेमाला, हंगरी, मार्शल द्वीप, माइक्रोनेशिया, नाउरू, पापुआ प्रभृति देशैः जॉर्डन पक्षतः प्रस्तुत प्रस्ताव विरोधे मतदानं कृतम्। मेरी माटी मेरा देश इत्यस्य कार्यक्रमस्य अंतर्गतम् अमृत कलशान् अथ च केरल राज्यस्य विभिन्नेभ्यः भागेभ्यः एकत्रितां मृत्तिकां स्वीकृत्य दिल्लीं प्रति आगन्तुं रेलयानं ह्यः एव तिरुवनन्तपुरम् इत्यतः प्रस्थितम्। एतस्मिन् गणे 25+ प्रखण्डेभ्यः 29+ स्वयंसेवकाः सम्मिलिताः सन्ति। दिल्ल्यां वायुप्रदूषणम् अधुना जनेभ्यः सङ्कटम् आवहति। राजधान्यां दिल्ल्यां सततं चतुर्थे दिने वायुगुणवत्ता सूचकांकः निकृष्टश्रेण्याम् एव अस्ति। वायुपरिष्करणे अधुना अपि नास्ति कापि आशा। तत्रैव एतस्याः समस्यायाः समाधानाय दिल्ली प्रशासनं समेत्य पंजाब हरियाणा प्रशासनं परस्परं आक्षेपन्ति सन्ति। आईसीसी विश्व चषक प्रतियोगितायाः अंतर्गतं ह्यः क्रीडिते द्वन्द्वे दक्षिण अफ्रीका दलेन पाकिस्तान दलं एकस्तोभेन पराजितम्। अनेन पराजयेन पाकिस्तान दलस्य उपांत्य चक्र प्रवेशः कठिनः अभवत्। पाकिस्तान दलेन तावत् दक्षिण अफ्रीका दलाय 170+ धावनांकानां लक्ष्यं स्थापितमासीत्। अधुना 6 स्पर्धासु 5 स्पर्धाः विजित्य दक्षिण अफ्रीका दलं अंकतालिकायां शीर्षस्थाने अस्ति। क्रिकेट विश्व प्रतियोगितायां अद्य स्पर्धाद्वयं क्रीडिष्यते। ऑस्ट्रेलिया न्यूजीलैंड दलयोः अथ च नीदरलैंड बांग्लादेश दलयोः क्रीडाद्वयं भविष्यतः। ऑस्ट्रेलिया दलाय एषा स्पर्धा महत्वपूर्णा आकल्यते। पुनरेकवारं प्रमुख वार्ताः। देशे अद्य 37 स्थानेषु आयोज्यन्ते वृत्तिमेलकानि। प्रधानमंत्री दृश्यश्रव्यमाध्यमेन 150,000 नवनियुक्तेभ्यः समर्पयेत् नियुक्तिपत्रं, सम्बोधनमपि कुर्यात्। अद्य छिंदवाड़ा इत्यत्र नैर्वाचनिकसंगरे समुपस्थास्यति गृहमंत्री अमितशाहः। तत्रैव दमोह इत्यत्र प्रचारयात्रां करिष्यति प्रियंका गांधी। मिजोरम राज्याय तुईचावंग इत्यत्र जेपी नड्डाः, अथ छत्तीसगढ़ राज्यस्य भानुप्रतापपुरे फरसगांव इत्यत्र च राहुल गांधी करिष्यति प्रचारयात्रायाः नेतृत्वम्। झारखंड राज्ये अद्य भवेत् भाजपा दलस्य संकल्पयात्रायाः समारोपः। रांची स्थिते हरमू मैदान इत्यत्र आयोक्ष्यमाणे मुख्य समारोहे सम्मिलितः भविष्यति भाजपाध्यक्षः जेपी नड्डाः।
गाजा इत्यत्र प्रवर्तमानासु वैमानिकाक्रमणस्थितिषु एव संयुक्तराष्ट्रमहासभायां मानवीयाधारे पारितं गतः संघर्षविरामपरः प्रस्तावः 20+ कृतं समर्थनं बन्धकमोचनम् अथ निर्बाधरूपेण गाजां यावत् मानवीयसाहाय्यप्राप्तेः आह्वानं कृतम्। क्रिकेट विश्व प्रतियोगितायां अद्य स्पर्धाद्वयं क्रीडिष्यते। ऑस्ट्रेलिया न्यूजीलैंड दलयोः अथ च नीदरलैंड बांग्लादेश दलयोः भवेत् क्रीडा द्वन्द्वः। गतदिने खेलिते द्वन्द्वे दक्षिणाफ्रीका दलेन पाकिस्तान दलं 1-0 पराभूतम् आसीत्। अधुना एतत् वार्ता संस्करणं सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।